ॐ सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम्। पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येशानः यदन्नेनातिरोहति। एतावानस्य महिमा अतो जायागुश्च पूरुषः। पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि। त्रिपादोर्ध्ववदैत्पुरुषः पादोऽस्येहा भवात् पुनः। ततो विश्वं यक्रामतो शासनानशने अभि। तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमधो पुरः। यत्पुरुषेण हविषा देवायज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्म यध्मः शरद्धविः। सप्तास्यासन् परिदयः त्रिसप्त समिधकृताः। देवायज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तैर्यज्ञं वरेषि प्रोक्षन्नो पुरुषं जातमग्रतः। तेन देवा अयजन्ता साध्या ऋषयश्च ये। तस्मादिज्ञाः सर्वहुतः संभृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायव्यानु आरण्यान् ग्राम्याश्च ये। तस्मादिज्ञाः सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागुं च जज्ञिरे। तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्त एके चोभयादतः गावोह जज्ञिरे। तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कथिताभ्यकल्पयन्। मुखं किमस्य कौ बाहू कावूरूपाधावुच्येते। ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरुतरस्य यद्वैस्यः पद्यागुं शूद्रो अजायत। चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत। मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायत। नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्तत। पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकागुम् अकल्पयन्। वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे। सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते। धाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रदिशस्ततस्रः। तमेवं यद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते। यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्। तेह नाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः। अद्य सम्भूतपृथिव्यैरसाच्च विश्वकर्मणः संवर्तताधि। तस्य त्वस्था विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे। वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात्। तमेवं यद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय। प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते। तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः। यो देवेभ्यातपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः। नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः। देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात्। तस्य देवा असन्वसे रेश्चते लक्ष्मीश्च पत्न्यौ। अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्यात्तम् इष्टं मनीषाणाम् अमुं मनीषाणां सर्वं मनीषाणाम्। ॐ तच्चयोरावृणीमहे गातुयज्ञाय गातुयज्ञपतये दैवी स्वस्तिरस्तु नः। स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्त्वद्विपदे चञ्चतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः। स नः परुषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः। तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वं पारयानव्यो अस्मा स्वस्तिभिरति दुर्गाणि विश्वा पोश्च पृथिवी बहुलानवुर्वी भवातोकायतनयाय चयोः। विश्वानिनो दुर्गः जातवेदस्सिन्धुन्ननावा दुरितातिपर्षि अग्ने अत्रिवन्मनसा गुणानोऽस्माकं बोध्यविता तनूनां पृतनाजितगुं सहमानमुग्रमग्निगुं भुवेम परमासरस्ता आतु। स नः परुषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरुतात्यग्निः प्रत्नोषि कमेढ्यो अध्वरेषु सनाच्च होता नव्यः सस्सि स्वाञ्च आग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषक्तन्तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमपि संवसानो वैष्णवीन् लोकैहमादयन्ताम्। कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः।